अभिवादये। अयमहमस्मि तेजप्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ प्रमुखवार्ताः। पश्चिमबङ्गालस्य फाल्टा विधानसभासनेभ्यः सञ्जातमतदानं निरस्तम्। सर्वेषु मतदानकेन्द्रेषु मे मासिके 21 दिनाङ्के नियतं पुनर्मतदानम्। EVM इति यन्त्रे अनियमिततायाः कारणेन अधिपिञ्जं कृष्णश्लेषकस्थापनस्य मतदानकेन्द्र अधिग्रहणस्य च प्राप्ताः आसन् तत्र सूचनाः। विदेशमन्त्री डॉक्टर एस जयशंकरः जमैका, सूरिनाम, त्रिनिदाद, टोबैगो इत्येषां यात्रायामस्ति। आदिक्रमे असौ प्राप्तः जमैका देशं। तत्र उक्तवान् यद् व्यापारिकसमुदायान् भारतीयप्रवासिनश्च मिलनाय अस्मि उत्सुकः। समस्ते देशे अद्य नीट UG इति परीक्षा आयोज्यते। परीक्षा अपराह्नस्य 2 वादनं यावत् आरभ्य सायं 5 वादनपर्यन्तं भविष्यति। अभ्यर्थिभिर्प्रवेशपत्रेण सह किमपि एकं चित्रात्मकं परिज्ञानपत्रम् आनेतुमस्ति अनिवार्यता। ईरानदेशेन संयुक्तराज्य अमेरिका देशाय 14 बिन्दुभिः संयुक्तः प्रस्तावः प्रस्तुतः। 30 दिवसेषु लेबनान इत्यादिषु सर्वेषु क्षेत्रेषु युद्धसमाप्तिः, प्रतिबन्धस्य उत्सारणम् अथ सुरक्षा प्रतिज्ञानं च याचनायामस्ति। अस्मिन् प्रस्तावे ट्रम्प इत्यमुना असन्तोषः अभिव्यक्तः। बैडमिण्टन् थॉमस कप इत्यस्य उपान्त्यचक्रस्तरीय प्रतियोगितायां पराजयमवाप्य निर्णायकत्वेन भारतेन कांस्यपदकम् अधिगतं। लक्ष्य सेन इत्यस्य आघातः महद्भानये सिद्धः। फ्रांस दलेन 3-0 अङ्कान्तरालेन जिता इयं प्रतियोगिता। अथ वार्ताः विस्तरेण। पश्चिमबंगाल राज्यस्य 15 मतदानकेन्द्रेषु अनियमिततायाः समस्या कारणेन डायमंड हार्बर क्षेत्रस्य 4, मगरहाट पश्चिमक्षेत्रस्य 11 च प्रबलतया पुनर्मतदानम् अभवत्। सायं 5 वादनपर्यन्तं मगरहाट पश्चिमक्षेत्रे 86.11%, डायमंड हार्बर क्षेत्रे 87.60% मतदानम् अभवत्। वस्तुतः एप्रिल मासस्य 29 दिनाङ्के एतेषु केन्द्रेषु द्वितीयचरणस्य मतदानकाले EVM इति मतदानयन्त्रात् अवक्षेपसङ्घर्षयोः सूचना लब्धा आसीत्। एतस्मात् पुनर्मतदानाय निर्णयः गृहीतः। एतानि मतदानकेन्द्राणि दक्षिण 24 परगना इति अधिजनपदं सन्ति। अवधेयमस्ति यत् राज्यस्य समस्त आसनेषु प्रबलतया मतदानं सम्पन्नमस्ति। अथ मे मासिके 4 दिनाङ्के तदीयपरिणामः प्रकाशितः स्यात्। अथ पश्चिम बंगाल विधानसभा निर्वाचने फाल्टा इति आसने अपि विवादकारणात् निर्वाचनायोगस्य बृहत् निर्णयः सम्मुखमागतः। तावत् निर्वाचनायोगेन फाल्टा इति आसनस्य समस्तमतदानकेन्द्रेषु सञ्जातमतदानं निरस्तम्। आयोगेन विहितनिरीक्षणे मतदानप्रक्रिया प्रभाविता लक्षिता। अतः एतस्य समस्तेषु 85-200 मतदानकेन्द्रेषु मे मासिके 21 दिनाङ्के पुनर्मतदानं नियतीकृतम्। अथ मतगणना च ततः 24 दिनाङ्के नियता अस्ति। पश्चिमबंगालराज्ये मतगणनातः पूर्वं TMC इति दलं शीर्षन्यायालयात् आघातम् अवाप्नोत्। मतगणनायां केन्द्रीय सार्वजनिक क्षेत्रोपक्रमाणां कर्मचारिणां नियोजननिर्णयम् आलक्ष्य समाह्वानयाचिका TMC दलेन अभिलेखिता आसीत्। न्यायालयेन तस्यां याचिकायाम् अतिरिक्तम् आदेशं प्रदातुं सर्वथा निराकृतम्। एतत् आलक्ष्य भाजपादलेन TMC इति दलं भर्त्सितम्। भाजपादलीयः सांसदः सुधांशु त्रिवेदी सविशेषं विज्ञापितवान् यत् TMC दलम् 80 न्यायालयम् अगच्छत्। प्रतिवारं च अवमाननम् एव सम्मुखीकृतवान्। असौ कथितवान् यत् TMC दलस्य सदस्याः मिथ्यारोपात् ख्यापयन्तः सन्ति। जहां पर शांतिपूर्ण मतदान होने पर, हिंसा मुक्त मतदान होने पे, हत्याएं न होने पर किसी को समस्या उत्पन्न हो रही है, इससे बहुत साफ है कि हिंसा, दबाव, भय और आतंक के आधार के ऊपर जो सत्ता बनाने का प्रयास था वह आज पूरी तरीके से भरभराता जा रहा है और
संवैधानिक उपकरणों का इस प्रकार से दुरुपयोग करना और संवैधानिक संस्थाओं में बार बार जाकर न्यायालय को इतनी बार जाना, मुझे लगता है कि ये न सिर्फ आपकी राजनीतिक हताशा को दर्शाता है, बल्कि ये भी दर्शाता है कि संवैधानिक व्यवस्थाओं में आपकी आस्था नहीं है और उसका आप दुरुपयोग करना चाहते हैं। शीर्ष न्यायालयस्य निर्णयस्य स्वागतं कुर्वन् भाजपा सांसदः सुधांशु त्रिवेदी उक्तवान् यत् ममता बनर्जी इत्येषा स्वराज्यस्य एव आरक्षिबलेन न विश्वसिति। असौ सबलं वचनविशेषं ख्यापितवान् यत् ममता बनर्जी इत्यसौ कस्मिन्नपि न विश्वसिति, यतोहि अधुना सा जनतायाः विश्वासम् अपि न संधत्ते। मैं ममता जी से कहना चाहता हूं, आज भरोसे का सवाल आपके खुद के ऊपर है। अपनी पुलिस और अपनी राज्य सरकार की एजेंसी पर भरोसा नहीं था, वो वहां पर खुद अंदर गई, अर्थात उनको अपने पर्सनल स्टाफ पर भी भरोसा नहीं था। तो जब भरोसा स्वयं तृणमूल कांग्रेस की सरकार को अपनी ही सरकार, अपने कर्मचारियों और अपने ऑफिस पर नहीं है, तो यह इसलिए है क्योंकि जनता का भरोसा पूरी तरीके से उठ चुका है। विदेश मंत्री डॉक्टर एस जयशंकरः जमैका, सूरीनाम, त्रिनिदाद, टोबैगो इत्येतेषां देशानां यात्रायाम् अस्ति। तत्र आदिक्रमे प्राप्तः असौ जमैका देशं। तत्र असौ एतदपि उक्तवान् यत् व्यापारिकसमुदायान् भारतीयान् प्रवासिनश्च मिलनाय अहम् उत्सुकः अस्मि। अथ अद्य समस्ते अपि देशे अद्य नीट यूजी इति परीक्षा आयोज्यते। परीक्षा अपराह्नस्य 2 आरभ्य सायं 5 पर्यन्तं भविष्यति। अभ्यर्थिभिः प्रवेशपत्रेण सह किमपि एकं चित्रात्मकं परिज्ञानपत्रम् आनेतुम् अनिवार्यता उदीरिता अस्ति। अन्ताराष्ट्रीय विपण्याम् इन्धनानां मूल्ये प्रायः 50% मितस्य वृद्धौ सति प्रशासनेन देशस्य सामान्यजनेभ्यः पेट्रोल डीजल इत्येतयोः तैलयोः मूल्यं स्थिरं स्थापितमस्ति। एतेन हि 90% जनाः लाभान्विताः सन्तुष्टाश्च सन्ति। एतेन सहैव 14.2 किलोग्राम भारयुतानां गृहगतवाति भाण्डानां मूल्ये अथ देशवर्ति विमाननसमायेभ्यः विमानेन्धन मूल्ये अपि परिवर्तनं न कृतम् अस्ति। आहत्य प्रायः 80% मितानां पेट्रोलियम इत्युत्पादानां मूल्येषु स्थिरता अस्ति। तत्रैव औद्योगिकप्रयोगार्थम् उपयुज्यमाने इन्धनमूल्ये स्वल्पमात्रायां वृद्धिः कृता अस्ति। आंध्र प्रदेश, अरुणाचल प्रदेश, हरियाणा, चंडीगढ़, मध्य प्रदेश, छत्तीसगढ़ इत्येतेषु स्थानेषु जनगणना 2027 इत्यस्य प्रथमचरणान्तर्गतं गृहसूचीक्रमः गृहगणनादिकार्यम् आरब्धमस्ति। एतत् हि कार्यं मे मासस्य 30 दिनाङ्कं यावत् भविष्यति। एषु राज्येषु केन्द्रशासितप्रदेशेषु च एतत् कार्यं स्वगणनायाः 15 दिनात्मकस्य अवधेः समाप्तेः अनन्तरम् आरब्धमस्ति। एतस्मिन् प्रशिक्षिताः गणनाकर्तारः प्रतिगृहं गत्वा विवरणसंग्रहं करिष्यन्ति। एतन्मध्ये स्वगणनायाः सुविधा नगरनिगमक्षेत्रे दिल्ल्यां, राजस्थाने, महाराष्ट्रे, मेघालये, झारखण्डे चापि समारब्धा अस्ति। एषा सुविधा अध्यन्तर्जालं मे मासस्य 15 दिनाङ्कं यावत् भविष्यति। एतस्य अनन्तरं मे मासस्य 16 दिनाङ्कात् जून मासस्य च 14 दिनाङ्कं यावत् प्रतिगृहं गत्वा सूचनासङ्कलनं करिष्यते। अपरत्र बिहार राज्ये स्वगणनायाः 15 दिनात्मकः अवधिः परह्यः समाप्तः जातः। सम्प्रति राज्ये गृहसम्पर्कं विधाय सूचीकरणं गणनादिकार्यं च आरब्धं भविष्यति। अस्य मासस्य 31 दिनाङ्कं यावच्च एतत् कार्यं प्रभविष्यति। लोकसभाध्यक्षेण ओम बिर्ला इत्येतेन ऐषमः महत्वपूर्णाः नियुक्तयः कृताः सन्ति। लोकसभाध्यक्षः भाजपा सांसदं वैजयन्त पाण्डा इत्येतं लोकसभायाः लोकोपक्रमसमित्याः अध्यक्षत्वेन नियुक्तवान्। एतस्यां समित्यां लोकसभायाः 15 राज्यसभायाश्च 7 सदस्याः सम्मिलिताः सन्ति। सहैव अध्यक्षवर्यः कांग्रेस सांसद के.सी. वेणुगोपालं वर्षलोकलेखा समित्याः अध्यक्षत्वेन च नियुक्तवान्। भाजपा सांसदः डॉक्टर संजय जायसवालः प्राक्कलन समितेः अध्यक्षत्वेन अथ सांसदः डॉक्टर फग्गन सिंह कुलस्तेः च अनुसूचित जनजाति कल्याण समित्याः अध्यक्षत्वेन नियुक्तौ। प्रसिद्धः गीतकारः लेखकश्च प्रसून जोशी प्रसारभारत्याः नवीनः अध्यक्षः नियुक्तः अभवत्। सूचना प्रसारण मन्त्रालयस्य एतस्मिन् निर्णये केन्द्रीय मन्त्री अश्विनी वैष्णवः उक्तवान् यत् तस्य नेतृत्वे प्रसारभारती नवीनाम् ऊर्जां सृजनात्मक दिक् च प्राप्नुयात् इति। अवधेयमस्ति प्रसून जोशी साहित्य विज्ञापन
चलच्चित्रजगति विशिष्टख्यातिं धारयति। तदीयरचनाः भारतीयसंस्कृतेः गाम्भीर्यं ख्यापयन्ति। अतः प्रागसौ केन्द्रीयचलच्चित्रप्रमाणनमण्डलस्य अध्यक्षः अपि आसीत्। भारत प्रशासनेन रोहित जैनः भारतीय रिजर्व बैंक इत्येतस्य नवीनः डिप्टी गवर्नर इति नियुक्तः। एतस्मिन् सम्बन्धे विगतदिने अधिसूचना प्रकाशिता। प्रशासनेन तावत् RBI अधिनियम 1934 इत्येतस्य प्रावधानानाम् अन्तर्गतम् इयं नियुक्तिः विहिता अस्ति। रोहित जैनः प्रकृते RBI इत्येतस्य कार्यकारी निदेशकपदे कार्यरतः अस्ति। अथ तदीय नियुक्तिः मे मासिकात् 3 दिनाङ्कात् अर्थात् अद्य प्रभृति प्रभाविनी भवेत्। असौ आगामि वर्षत्रयाय एतस्मिन् पदे स्यात्। रोहित जैनः T रविशङ्करस्य स्थानं ग्रहीष्यति, यस्य हि कार्यकालः सद्यः एव समाप्तः अभवत्। अथ अद्य देहली मेट्रो रेल कॉर्पोरेशन इत्यस्य स्थापना दिवसः। तावत् 95-19तमे वर्षे अद्यतनदिने एव DMRC इति अस्तित्वे आगतम्। एनेन हि देहली मेट्रो इति रूपेण देहल्याः राष्ट्रीय राजधानी क्षेत्र निवासिभ्यः विश्वसनीयं सुखकरं सुरक्षितं च नगरस्य परिवहनस्य विकल्पं प्रदत्तं, यद्धि अद्य उन्नत प्रौद्योगिकी सुविधाभिः वैश्विक मानकैश्च युक्तं भव्यानुभवत्वेन सिद्धम् अस्ति। ईरान देशेन संयुक्त राज्य अमेरिका देशाय 14 बिन्दुभिः संयुक्तः प्रस्तावः प्रस्तुतः। 30 दिवसेषु लेबनान इत्यादिषु सर्वेषु क्षेत्रेषु युद्धसमाप्तिः, प्रतिबन्धस्य उत्सारणम् अथ सुरक्षा प्रतिज्ञानं च याचनायाम् अभिहितमस्ति। अस्मिन् प्रस्तावे ट्रम्प इत्यमुना असन्तोषः अभिव्यक्तः। अथ खेलवार्तासु थॉमस कप इति उपान्त्यचक्रस्तरीय प्रतियोगितायां पराजयम् अवाप्य निर्णायकत्वेन भारतेन कांस्यपदकम् अधिगतम्। लक्ष्यसेन इत्यस्य आघातः महद्हानये सिद्धः भारताय। फ्रांस दलेन तत्र 3-0 अङ्कान्तरालेन भारतं विरुध्य इयं प्रतियोगिता विजिता। प्रियाः वार्तावली वीक्षकाः, संस्कृतजगता सम्बद्धवार्तावली इति कार्यक्रमस्य पुनः प्रसारणं भवन्तः रविवासरे अर्थात् अद्य प्रातः 7 वादने द्रष्टुं शक्नुवन्ति। पश्यन्तु तावत् कार्यक्रमेण सम्बद्धम् एतत् साम्प्रतिकं प्रचारचलच्चित्रम्। हविषा जुहोमि साइन 7.5 डिग्री हिमाद्र वेद भावनः 0.000010 के बीच में सिर्फ अंतर है, जो अभी का हमारा जानने वाला साइन 7.5 डिग्री है और उस जमाने का साइन 7.5 डिग्री है, उसमें इतनी सटीकता है। सर्वे जनाः वाचा स्मरन्तु गजाननम्। एतद्वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनरुपस्थास्यामः। तावत् मङ्गलं भूयात्।